अस्याम ईपीजी पाठशालायां भवतां सर्वेषां स्वागतम् अभिनंदनं व्याहरामि। अहं डॉक्टर शंभु कुमार झा जगद्गुरु रामानंदाचार्य राजस्थान संस्कृत विश्वविद्यालये वेद विभागे प्राध्यापकोऽस्मि। अद्यतनीयः पाठः वर्तते स्फोटः। स्फोटः वैयाकरणानाम् अतिप्रियः विषयः यत्र अर्थनिष्पादनस्य कश्चित् चमत्कारः वर्तते। वैयाकरणानां स्फोटज्ञानादेव ब्रह्मसिद्धिः अर्थज्ञानं च भवति भविष्यति च। अत्र स्फोटवादे कियन्तः स्फोटाः सन्ति तत्रापि वर्तते भेदः, विसंवादोऽपि वर्तते। यथा मीमांसकः स्फोटवादं न सहते, स्फोटवादे तेषां विश्वासः नास्ति। यतोहि अस्माकं देशे यावन्तः सम्प्रदायाः विद्यन्ते तावन्तः विचाराः प्रसृताः। सम्प्रदाय शब्दः यद्यपि सम्प्रति समाजे कदाचित् विसंवादस्य विषयः भवति, अयं साम्प्रदायिकः प्रतिभाति। सम्प्रदाय शब्देन किं गम्यते? लिखति तत्र टीकायां सम्यक् प्रदीयते शिष्येभ्यः इति सम्प्रदायः। शिष्येभ्यः सम्यक् प्रदीयते। ज्ञानस्य या परंपरा वर्तते एकस्यां परंपरायाम् अवस्थितो भूत्वा जनः समाजः सर्वं कदाचिदपि न ज्ञास्यति। यतोहि अत्र परंपरा भिन्ना वर्तते। यतोहि वदति शास्त्रकारः श्रुतिर्विभिन्ना स्मृतिर्विभिन्ना नैको मुनिर्यस्य वचः प्रमाणं तत्र इदं नास्ति यत् श्रुतिः प्रमाणभूता न वर्तते, श्रुतिः सर्वदा प्रमाणभूता अस्ति। यावत्यः श्रुतयः विद्यन्ते तासां सर्वासां श्रुतीनां तु प्रमाणत्वे न क्वापि संदेहः कर्तव्यः न संदेहः भवति। सर्वासां श्रुतीनां प्रमाणम् अवश्यमेव भवति। सर्वेऽपि ऋषयः अस्माकं परंपरायां प्रमाणभूताः सन्ति। तस्मात् ये केचन वादाः ऋषिभिः प्रदर्शिताः सर्वेऽपि वादाः आदरणीयाः तथा च पठनीयाः विद्यन्ते। तेषां सर्वेषां वादानाम् आदरः प्रकारान्तरेण अस्माकं समाजे भवत्येव। यो हि वादः स्फोटवादः अत्र चिन्त्यते चर्च्यते स सर्वथा नवीनः नास्ति। स्फोटः इत्युक्ते कः पदार्थः? स्फुटति अर्थः अनेन इति स्फोटः। स्फोटसिद्धान्तः पूर्वमेव उक्तं यत् वैयाकरणानाम् अतिप्रियः सम्प्रदायः वादः वर्तते यत्र अर्थप्रतिपादनस्य शब्दस्य नित्यत्वपक्षः च अनेनैव वादेन वैयाकरणः समर्थितः। स्फोटसिद्धान्तः व्याकरणदर्शनस्य आधारस्तंभ इव प्रतिभाति। व्याकरणदर्शने शब्दस्य सर्वे पक्षाः निरूपिताः। शब्दस्य नित्यत्वे अनेके वादाः पठिताः। नित्यत्व प्रकरणे स्फोटवादस्य चिन्तनम् अवश्यमेव भवति। शब्दार्थयोः कीदृशः सम्बन्धः नैसर्गिकः कृत्रिमो वा विचारितः। अर्थतत्त्वं विना शब्दस्य किं प्रयोजनम् अस्ति? शब्द एव अर्थे परिणम्यते। एतादृशः सकलोऽपि विषयः स्फोटस्य। स्फोटचिन्तने शब्दार्थयोः पर्यायेन चिन्तनं भवति।
वैयाकरणानां विचारे शब्दार्थौ न भिन्नौ स्तः। अस्मात् कारणात् व्याकरणदर्शनस्य मर्मज्ञः भर्तृहरिः वाक्यपदीये स्फोटेन साकं ध्वनितत्त्वस्य च निरूपणं कृतवान्। शब्दस्यैव विवर्तोऽर्थः इति मन्यते। वाक्यस्फोटे किं भवति? अर्थेन सह शब्दस्य प्रायोगिकं चिन्तनं प्रसरति। वाक्ये तत्त्वद्वयं स्फोटः ध्वनिश्च। स्फोटः अर्थं निगमयति, तत्र ध्वनिः व्यवहारं साधयति। स्फोट विज्ञानादेव शब्दस्य वास्तविकं यथार्थचिन्तनं विधीयते। स्फोट शब्दार्थः। स्फोट शब्दः व्याकरणशास्त्रे प्रायेण सर्वत्र चर्चितः वर्तते। पाणिनीय अष्टाध्याय्यां च स्फोटस्य नामोल्लेखः पठ्यते। वाक्यपदीये सिद्धान्तोऽयं सर्वतोभावेन परिष्कृतः दृश्यते। हरदत्तस्य पदमञ्जर्यां नागेशस्य च स्फोटवादे स्फोटायनस्य चर्चा प्राप्यते। अयमेव स्फोटायनः अस्य निरूपकः। विषयस्योपक्रमः सूत्रमाध्यमेन पाणिनिव्याकरणे दृश्यते। अभं स्फोटायनस्य पदमञ्जर्यां च स्फोटायनः स्फोटप्रतिपादनपरो वैयाकरणाचार्यः। स्फोटवादे च वैयाकरणनागेशः स्फोटायन ऋषेर्मतं परिष्कृत्योक्तवांस्तेन प्रीयतां जगदीश्वरः प्रीयतां जगदीश्वरः। तत्त्वबोधिनी टीकायां च स्फोटः अयनं पलायनं यस्य सः स्फोटप्रतिपादनपरः वैयाकरणः तस्य स्फोटायनस्य। स्फोटशब्दः स्फुटविकसने इत्यस्मात् धातोः सकाशात् निष्पन्नः। स्फोटवादे नागेशेन व्युत्पत्तिः प्रदर्शिता। स्फुटति प्रकाशतेरर्थोऽस्मादिति स्फोटः वाचक इति यावत्। स्फुटति अर्थः यस्मात् इति स्फोटः कौण्डभट्टः सर्वदर्शन संग्रहे स्फुट्यते व्यज्यते वर्णैरिति स्फोटो वर्णाभिव्यङ्ग्यः स्फुटति स्फुटीभवत्यस्मादर्थ इति स्फोटोऽर्थ प्रत्यायकः। अर्थात् स्फोटात् अर्थस्य प्रकाशनं भवति। प्राचीनाचार्याणां सिद्धान्ते स्फोटे नास्ति कश्चित् विसंवादः। वर्णन प्रसंगे शाब्दिको भेदः क्वचित् दृश्यते। अन्तः बाह्य प्रयत्नाभ्यां यः मूलध्वनिः निस्सरते स स्फोटः यथा वाक्पदीये। यः संयोग विभागाभ्यां करणैरुपजन्यते स स्फोटः शब्दजाः शब्दाः ध्वनयोन्यैरुदाहृतः। उच्चरितः ध्वनिरुच्चरणेन सह तिरोहितो भवति तथा तस्मिन्नेव क्षणे प्रतिध्वनिम् उत्पादयति यः सर्वासु दिक्षु मूलध्वनेः प्रतिबिम्बरूपे प्रसरति। मूलध्वनेरेव स्फोटः तस्मात् स्फोटात् उत्पन्नः शब्दः ध्वनिरूपतरङ्गमिव चलति। यथा चाह वीची संतानवच्च श्रोत्रं 10 दिक् अवस्थितानाम् उपगच्छति। अस्य तरङ्गस्य प्रसारः मूलस्फोटस्थानात् यथा यथा दूरं गच्छति तथा क्षीणतरो भवति। वाक्यपदीये टीकायां मृदङ्गध्वनिरिव प्रतिपादितं। यथा भेरीदण्डाभिघातस्य कार्यपरम्परा दूरम् अनुपतति अस्य स्फोटस्य प्रबलः समर्थकः व्याडिः वदति शब्द एक एव नित्यः अखण्डश्च। ध्वनिभिर्व्यज्यते शब्दः ध्वनिर्द्विधा विभक्तः प्राकृतः वैकृतश्च। वाक्यमेव सार्थकम् अर्थस्य ज्ञानं वाक्यादेव जायते। शब्दार्थयोर्संभेदे व्यवहारे पृथक् क्रिया यतः शब्दार्थयोस्तत्त्वम्
एकं तत्समवस्थितम्। भगवान् पतञ्जलिः महाभाष्ये शब्दस्य नित्यत्वपक्षं प्रतिपादितवान्। शब्दो नित्यः, नित्ये च शब्दे वर्णः कूटस्थः निर्लेपः विकाररहितश्च भवति। वर्णस्य केनापि प्रकारेण क्षयो न संभवति। नित्य शब्दः श्रोत्रेन्द्रियगोचरो भवति। कर्णविवरे आकाशं व्यष्टिभावेन भवति। कर्णे यदा आकाशः उपलभ्यते तदेव श्रोत्रपदवाच्यम्। तत्रैव शब्दस्य साक्षात् गतिः उपलब्धिश्च मन्यते। इन्द्रियं सदा सम्बन्धितं विषयम् एव गृह्णाति। श्रोत्रे तावत् अपरं स्थानं शब्दग्रहणाय गच्छेत्। एतस्मादेव कारणात् शब्दस्य नैजं स्थानम् आकाशमिति। आकाशस्तत्र उपलभ्यते, अतः शब्दग्रहणं तत्र कल्पते। यथा चाह श्रोत्रोपलब्धिर् बुद्धिर्निग्राह्यः प्रयोगेनाभिज्वलितः आकाशदेशः शब्दः एकं च पुनराकाशम्। लक्षणेऽस्मिन् प्रयोगेनाभिज्वलितः इत्यस्य तात्पर्यं वर्तते शब्दः सदा सर्वत्र विद्यते तर्हि कथं न उपलभ्यते। शब्दस्योपलब्धिः उच्चारणेन भवति। प्रयोगशब्देन अत्र ध्वनिर्वा वर्णो वा प्रोक्तः। शब्दः नोत्पद्यते किं तर्हि ध्वनिना विद्यमानो हि शब्दः प्रकाशितो भवति। ध्वनिः स्फोटं प्रकाशयति। आकाशाश्रितः शब्दः अस्य तात्पर्यं भवति। यथा आम्रफले समानाः रूपरसगन्धादयः तथैव आकाशाश्रितः शब्दः समान एव। आकाशस्य व्यावहारिको विभागः कल्प्यते व्यष्टिभेदात्। समष्टिरूप आकाशम् एकमेव। समानाश्रयात् समानो धर्मः स्फोट एक एव इति नागेशस्य मतम्। तत्र पुनः प्रश्न उदेति शब्दः एकः तर्हि भेदो कथं दृश्यते। सभायां कक्षायां प्रवचने व्याख्याने भेदः साक्षात् दृश्यते। किं कारणम् अत्र? अस्य समाधानं वर्तते आकाश एक एव तथापि भेदो भवति। गृहाकाशः, वनाकाशः, घटाकाशः, दहराकाशः इत्यत्र देशभेदात् पुरुषभेदात् च ज्ञायते। पुरुषः यस्मिन् स्थाने भवति तेनाकाशेन सह तस्य साक्षात् सम्बन्धो जायते व्यवहारे। तेन पुरुषेण उच्चारितः शब्दः तत्रैव स्फुटति अर्थात् प्रकाशपथम् आगच्छति, न तत्र वास्तविको भेदः। स्फोटस्य प्रयोजनं शब्दोच्चारणस्य कश्चित् क्रमो भवति। उच्चारणे कालभेदः संभवति। क्रमेण एकैको वर्णः निश्चरति मुखात् तथैव विनष्टश्च जायते। एककालावच्छेदेन सम्पूर्णो ध्वनिः श्रुतिगोचरो न भवति तर्हि कथं वक्तुं शक्यते यत् ध्वनिभिर्निर्मितस्य शब्दस्य ज्ञानम् एककाले भवेत्। निरुक्ते अयमाक्षेपः अनित्यत्वनिरूपणे पठितः। यथा अयुगपद उत्पन्नानां वा शब्दानाम् इतरेतरोपदेशः शास्त्रकृतो योगश्च। आक्षेपः कात्यायनस्यापि श्रूयते वार्तिके। पौर्वापर्यम् अकालव्यवेतं संहिता चेत् पूर्वापराभावात् असंहितम् एकवर्णवर्तित्वाद् वाचः उच्चारितप्रध्वंसितत्वाच्च वर्णानाम्। महाभाष्ये पतञ्जलिः गौः शब्दम् उदाहरन् गौडिति यावत् गकारे वाक् वर्तते न औकारे न विसर्जनीये, यावत् औकारे न गकारे न विसर्जनीये, यावत् विसर्जनीये न गकारे न औकारे। अयम् अर्थः गौः इति पदस्योच्चारणे गकारः यस्मिन् क्षणे
व्यक्तो भवति न तत्र औकारः विसर्गश्च भवतः। औकारस्योच्चारणे गकारः नष्टो जायते विसर्गस्तत्र अनुत्पन्न एव। तथैव विसर्गस्योच्चारणे गकारः औकारश्च अनुपलब्धौ नष्टौ वा। अतः न कस्यापि शब्दस्य उच्चारणम् एकस्मिन् क्षणे भवेत्। उच्चारितस्य शब्दस्य क्रमभङ्गश्च जायते नष्टश्च भवति वर्णः उक्तं च पतञ्जलिना। न हि वर्णानां पौर्वापर्यम् अस्ति। किं कारणम्? एकवर्णवर्तित्वात् वाचः उच्चारित प्रध्वंसितत्वाच्च वर्णानाम् एकैकवर्णवर्तिनी वाक् न द्वौ युगपद् उच्चारयति। अस्यां परिस्थितौ शब्दो भवति अनित्यः। तद्वारणाय नित्यत्व स्थापनाय च शब्दार्थज्ञानाय च स्फोटो विधीयते। स्फोटस्यास्तित्वं स्वीकृत्य उपर्युक्तः समस्तः आक्षेपः निरस्तो भवति। स्फोटवादे वैयाकरणानां कश्चित् गूढः गभीरः प्रयासो दृश्यते। शब्दस्यार्थेन सह संयोगः स्फोटवादे भवति। अन्यथा उच्चारितः शब्दः वक्तृमुखात् सव्य एव विनष्टो भवेत्। विनष्टस्य शब्दस्य कथं पुनः विचारः? सर्वं तथ्यं विचार्य व्याकरणे स्फोटवादस्य निरूपणं सप्रमाणं दृश्यते। शब्दकौस्तुभे भट्टोजी दीक्षितः स्फोटस्य वर्गीकरणं कृतवान्। तत्र 8 विभागाः कृताः। वर्णः सार्थकः भवति। पदं सार्थकं, वाक्यं सार्थकं, अखण्डं पदं सार्थकं, अखण्डं वाक्यं सार्थकं, जातिवर्णः सार्थकः, जातिपदं सार्थकं, जातिवाक्यं सार्थकं। तत्र 8 स्फोटाः इति सिद्धान्तः। वर्णस्फोटः, पदस्फोटः, वाक्यस्फोटः, अखण्डवाक्यस्फोटौ एते 5 व्यक्तिस्फोटाः। वर्णपदवाक्यभेदेन 3 जातिस्फोटाः। अयमेव स्फोटः ध्वनिश्च वाक्यं वाक्यार्थश्च। उपर्युक्तानां 8 गणना वाक्यपदीये च वर्तते। वर्णस्फोटो, पदस्फोटो, वाक्यस्फोटस्तथा परौ स्फुटावुदीरितौ विज्ञे अखण्डपदवाक्ययोः वर्णजातिस्ततो ग्राह्यो पदजातेस्तथैव च इत्येवम् 8 स्फोटो वाक्यजातेस्ततः क्रमात्। नागेशभट्टः परमलघुमञ्जूषायां स्फोटस्त्रिधा। तत्रापि जातिव्यक्तिभेदेन पुनः सोढा अखण्डपद स्फोटो अखण्डवाक्यस्फोटश्चेति संकलनया 8 स्फोटाः। ध्वनिः स्फोटश्च। स्फोटो नित्यः नात्र पौर्वापर्यभागोऽवगम्यते न च कश्चन क्रमो निर्धारितः अस्ति। ध्वनौ पौर्वापर्यभावो भवति। ध्वनेः पौर्वापर्यात् स्फोटे क्रमस्य प्रतीतिर्भवति। उक्तं च भर्तृहरिणा। नादस्य क्रमजातत्वान्न पूर्वो नापरश्च सः अक्रमः क्रमरूपेण भेदवान्निविगृह्यते। शब्दः स्फोटः ध्वनिस्तस्य गुणः। ब्रह्माण्डे सर्वत्र अणौ परमाणौ च स्फोटोऽस्ति। परमाणौ प्रतिक्षणं स्फोटः स्वीक्रियते। शब्दस्य गुणो ध्वनिः। ध्वनिर्द्विधा विभज्यते। प्राकृतः मौलिकः नित्यस्य, द्वितीयः अस्ति वैकृतः अनित्यश्च। ह्रस्वदीर्घादयो भेदाः प्राकृतध्वनौ कल्प्यन्ते। नित्यत्वात् स्फोटे कालभेदः नैव स्वीक्रियते। स च कालरूपः स्वयमेव। स एव ह्रस्वः, दीर्घः, प्लुतः, भूतः, भविष्यः, वर्तमानश्च। सर्वोऽपि भेदः ध्वनौ सिद्ध्यते। उक्तं च भर्तृहरिणा। स्फोटस्याभिन्नकालस्य ध्वनिकालानुपातिनः ग्रहणोपाधिभेदेन वृत्तिभेदं प्रचक्षते। स्वभावभेदान्नित्यत्वं
ह्रस्वदीर्घप्लुतादिषु प्राकृतस्य ध्वनेः कालः शब्दस्येत्युपचर्यते। प्राकृतध्वनिस्फोटयोः तावत् कश्चित् विलक्षणः सम्बन्धः श्रूयते। स्फोटः बिम्बरूपः, प्राकृतध्वनिश्च प्रतिबिम्बरूपः। सम्पूर्णं ब्रह्माण्डमिदं तस्यैव स्फोटस्य प्रतिबिम्बनं वर्तते। यथा जलमध्ये सूर्यचन्द्रयोः प्रतिबिम्बः दृश्यते, कंपमाने जले बिम्बश्च चलते, चञ्चलः प्रतिभाति, तथैव नित्यस्फोटः सर्वव्यापकः स्थिरश्च भवति। स्फोटात् ध्वनिर्निर्गच्छति, प्राकृतध्वनिरेव सकलाम् आकृतिं रचयति। प्राकृतध्वनौ वृत्तिभेदो न कल्प्यते। सत्त्वरजस्तमो गुणाः अत्र साम्यावस्थायां भवति। तस्मात् मूलप्रकृतौ तिस्रः वृत्तयः सात्विकः, राजसः, तामसः पृथक् न कल्प्यन्ते। प्रतिबिम्बं यथान्यत्र स्थितं तोयक्रियावशात् तत्प्रवृत्तिमिवान्वेति सधर्मस्फोटनादयः। स्फोटस्य वर्णस्य ग्रहणे हेतुः प्राकृतो ध्वनिरिष्यते। वृत्तिभेदे निमित्तत्वं वैकृतः प्रतिपद्यते। वैकृतध्वनिः शब्दोच्चारणानन्तरम् इत्युक्ते गते व्यतीते प्राकृतध्वनौ वृत्तिभेदेन यो ध्वनिः भवति स वैकृतध्वनिः। अस्य ध्वनेः प्रभावः स्फोटेनैव मन्यते। अनुरणनकारणात् शब्दे भेदो न सिद्ध्यति। यथा द्रुतवृत्त्या विलम्बितवृत्त्या वा कश्चित् मन्त्रोच्चारणं करोति, तत्र मन्त्रशास्त्रपारङ्गतो विद्वान् अवश्यमेव जानाति स एव मन्त्रः, सा एव ऋक् अनेन उच्चार्यते। वृत्तिभेदात् नात्र मन्त्रभेदो जातः यथा चाह भर्तृहरिः। शब्दस्योर्ध्वाभिव्यक्ते वृत्तिभेदे तु वैकृताः ध्वनयः समुपोहन्ते। स्फोटात्मा तेन भिद्यते। स्फोटस्य ग्रहणं केन साधनेन भवति? प्राकृतध्वनिः अत्र साधनत्वेन उक्तः। वृत्तिभेदकारणात् वैकृतध्वनिः शब्दान्तरेण वच्मि तावत् सारल्येन शब्दोच्चारणे स्फोटः अभिव्यज्यते। अस्मिन् यः प्राकृतध्वनिः तेन शब्दस्य ज्ञानं सम्पद्यते। बुद्धिः तं गृह्णाति। अनन्तरं यः अनुरणनरूपो ध्वनिः श्रूयते तेन वृत्तिभेदः कल्प्यते। वैकृतध्वनिः प्राकृतध्वनेः विकारः। वैकृतध्वनौ वृत्तयः सर्वाः वसन्ति। ध्वनिना कस्य संस्कारः सम्पद्यते इत्यत्र त्रयः पक्षाः श्रूयन्ते। शब्देन इन्द्रियस्य संस्कारः, ध्वनिना शब्दस्य संस्कारः, ध्वनिना इन्द्रियशब्दयोः संस्कारः। इन्द्रियस्यैव संस्कारः शब्दस्येभोभयस्य वा क्रियते ध्वनिभिर्बाधाः त्रयोभिव्यक्तवादिनां। पुण्यराजस्य मते उत्पन्नो ध्वनिः कर्णेन्द्रियं शोधयति। तेन शब्दस्योपलब्धौ साधनम् अभिव्यङ्ग्यानुमेयातीन्द्रियशक्तिभिः इन्द्रियसंस्कारः सम्पद्यते। इन्द्रियं संस्कुर्वन् ध्वनिः शब्दम् अभिव्यञ्जयति। यदि अत्र शङ्का भवेत् सजात्याव्यञ्जकेन भाव्यं ध्वनिः शब्दात् भिन्नः विजातीयः तदा कथं कार्यं कुर्यात्? अस्य समाधानं कुमारिलभट्टेन दत्तं। पार्थिवो घटः दीपस्तु तेजसः। अत्र विजातिः दीपः घटम् अवश्यमेव प्रकाशयति। अस्ति अनयोः कश्चित् विशिष्टः प्रकाश्य प्रकाशभावसम्बन्धः। दीपेन घटसंस्कारो निगदितः। ध्वनिसंसर्गात् शब्दस्यैव संस्कारः, विषयस्यैव संस्कारः नेन्द्रियस्य। कुमारिलो ब्रूते यदि इन्द्रियस्य संस्कारो भवेत् एकदा संस्कृतम् इन्द्रियं सकलं शब्दं शृणुयात् तथा न भवति। ध्वनिः इन्द्रियशब्दयोः संस्कारकः। यथा चक्षुषा रूपग्रहणम् उक्तं। यदा चक्षुरिन्द्रियं विषयं प्रति गत्वा रूपं गृह्णाति
तदा दीपेन विषयेन्द्रियोः उभयोः संस्कारः संपद्यते। दीपः चक्षुः पटं च संस्करोति, तथैव ध्वनिरपि कर्णशब्दौ उभावपि संस्करोति। वर्णस्फोटः वक्तुर्मुखात् ध्वनिमाध्यमेन शब्दस्य प्रकाशो भवति। शब्दस्य प्रकाशनमात्रं ध्वनेः कार्यम्। शब्दे ये वर्णा भवन्ति प्रायेण सर्वे सहायकाः सन्ति अर्थप्रकाशने। तत्र प्रथमो वर्णः अस्पष्टः, तदनु द्वितीयः स्पष्टः, अग्रिमः स्पष्टतरः, अन्तिमश्च स्पष्टतमो भवति। अन्तिमो वर्णः पूर्ववर्णैः संस्कृतो मन्यते। स्फोटः अखण्डः एव उक्तं च नादैराहितबीजायाम् अन्त्येन ध्वनिना सह आवृत्तपरिपाकायां बुद्धो शब्दोऽवधार्यते। अत्र ज्ञानस्य कश्चित् क्रमो मन्यते। अंशज्ञानात् प्रारभ्यते, पूर्णज्ञाने च समाप्यते। मण्डनमिश्रस्फोटसिद्धौ एकं व्यावहारिकम् उदाहरणं दत्तवान्। स्वर्णकारस्य रत्नपरीक्षणस्य प्रक्रिया यथा प्रचलति तथैव अत्र ज्ञायते। रत्नस्य मूल्यनिर्धारणाय तस्य परीक्षणं क्रियते। प्रथमे परीक्षणे रत्नस्य सामान्यं ज्ञानं सम्पद्यते। अनन्तरं बहुभिः परीक्षणैः तस्य वास्तविकं स्वरूपं ज्ञायते तथा तस्य मूल्यं विधीयते। उक्तं च यथा रत्नपरीक्षिणः परीक्षमाणस्य प्रथमसमधिगमानुयाख्यातम् अनुपाख्येय प्रत्ययोपाहित संस्काररूपाहित विशेषायां बुद्धौ क्रमेण चरमे चेतसि चकास्ति रत्नतत्त्वं। वर्णस्फोट शब्दे वर्णपदस्यार्थोऽस्ति पदस्यावयवः प्रकृतिप्रत्ययश्च। प्रकृतिप्रत्ययाः तत्तद् अर्थवाचकः इति तदर्थः। द्विधा वर्णस्फोटः, वर्णजातिस्फोटः, वर्णव्यक्तिस्फोटः। व्याकरणप्रकरणज्ञानाय एव वर्णस्फोटः स्वीकृतः। शास्त्रप्रक्रियानिर्वाहको वर्णस्फोटः परं लघुमञ्जूषायां। पदस्फोटः गवादयो निश्चयेन अर्थप्रतिपादकाः सन्ति। एतेषु सार्थकेषु पदेषु वर्णानां पृथक् अर्थचिन्तनं नैव भवति, तस्मात् पदस्फोटः अङ्गीक्रियते। अत्रापि द्वौ भेदौ स्तः। पदजातिस्फोटः, पदव्यक्तिस्फोटः। पदव्यक्तिस्फोटः पुनर्द्विधा। सखण्डपदव्यक्तिस्फोटः, अखण्डपदव्यक्तिस्फोटः। जातिपक्षे पदस्फोटभेदो न सिद्ध्यति। वाक्यस्फोटः देवदत्तः पुस्तकं पठति। वाक्येऽस्मिन् पदानि पृथक् पृथक् दृश्यन्ते, परन्तु वैयाकरणाः पृथक् पदं न स्वीकुर्वन्ति, तथा वाक्यमेव ते जानन्ति। अखण्डवाक्यमेव अखण्डवाक्यार्थं निरूपयति। वाक्यस्फोटोऽपि द्विधा। वाक्यजातिस्फोटः, वाक्यव्यक्तिस्फोटः। पुनः वाक्यव्यक्तिस्फोटः द्विधा। सखण्डवाक्यस्फोटः, अखण्डवाक्यस्फोटः। जातिपक्षे न भेदो भवति। अष्टसु विभागेषु वाक्यस्फोटः प्रमुखः। यतोहि निराकाङ्क्षेन अर्थज्ञानं वाक्यादि भवति। पादादिभिः सम्यक् ज्ञानं च सम्पद्यते। उक्तं च नागेशेन। तत्र वाक्यस्फोटः मुख्यः। तस्यैव लोके अर्थबोधकत्वात् तेनैव अर्थसमाप्तेश्चेति वाक्यादेव अर्थावबोधः सम्पद्यते इति अर्थविभागः। वाच्यः, व्यङ्ग्यः, लक्ष्यश्च। भारतीयपरम्परायां शब्दस्य वाच्य लक्ष्य व्यङ्ग्यरूपा त्रयोर्थाः भवन्ति। अर्थः वाच्यस्य, लक्ष्यस्य, व्यङ्ग्यश्चेति त्रिधा मतः। येषां त्रयाणाम् अर्थानां कृते त्रिप्रकारकाः शब्दाः तिस्रश्च वृत्तयो मन्यन्ते। वाचकः, लक्षकः, व्यञ्जकः शब्दः। वृत्तिश्च तिस्रः: अभिधा, लक्षण,
व्यंजना च अर्थोपि त्रिधा वाच्यः लक्ष्यः व्यंग्यश्च उक्तं च साहित्य दर्पणे वाच्योऽर्थोभिधया बोध्यो लक्ष्यो लक्षणया मतः व्यंग्यो व्यंजनया तास्युः तिस्रः शब्दस्य शक्तयः। अत्रेदं ध्यातव्यं वर्तते वाच्यादित्रयाणाम् अर्थानां कृते यः उपर्युक्तः विभागः प्रदर्शितः स च विभागः शब्दोपाधीनां वर्तते। शब्दानां विभागः नास्ति यतो हि शास्त्रे क्वापि एषा व्यवस्था न दृश्यते यत् अमुकः शब्दः वाचकोऽस्ति अयं च लक्षकः एष च व्यञ्जकः। एतादृशः विभागः शब्दानां नैव दृश्यते। एकैव शब्दः वाचकः भवति लक्षकोऽपि भवति पुनः व्यञ्जकश्च। यथा गर्धवः चरति अस्य वाक्यस्य अर्थः गर्धवः चतुष्पादो जन्तुविशेषः इति गम्यते। अयं मुख्यार्थः अभिधेयः वाच्यो वा वर्तते। तत्रैव यदि वाक्यं स्यात् मोहनः गर्धवः अस्ति इत्यत्र गर्धव शब्दस्य अर्थः पशुविशिष्टो नास्ति यतो हि मोहनो मनुष्यो वर्तते। तस्मात् अत्र गर्धव शब्दस्य अर्थः पशुविशेषः बाधितो भवति तथा सादृश्य संबंधेन अर्थः मंदबुद्धिरिति सिद्ध्यति। अयमर्थः गौणः लक्ष्यः लाक्षणिको वास्ति। अनेन वाक्येन सिद्ध्यति यत् मोहनस्य बुद्धिः अतिशयेन मंदो वर्तते। एकस्यैव वाक्यस्य त्रयोऽर्थाः सम्पन्नाः। पशुविशिष्टः वाच्यः मंदबुद्धियोगात् अनयोः सादृश्य संबंधः इति लक्ष्यः अतिशयेन मंदबुद्धिरिति व्यंग्यः। वाच्यार्थो मुख्यार्थः इति त्रिधा विभक्तेषु अर्थेषु वाच्यार्थः प्रधानः। मुख्यार्थ इत्युक्ते अन्वर्थकं नाम यथा शरीरे सर्वेषु अवयवेषु मुखस्य प्रामुख्यं तथैव अर्थेषु वाच्यार्थः प्रधानः। अयमेव भावः मुकुलभट्टेन अभिधावृत्तिमातृकायां प्रकटितः। शब्दव्यापारात् यस्यावगतिस्तस्य मुख्यत्वं स हि यथा सर्वेभ्यो हस्तादिभ्यो अवयवेभ्यः पूर्वमुखम् अवलोक्यते तद्वदेव सर्वेभ्यः प्रतीयमानेभ्यः अर्थान्तरेभ्यः पूर्वम् अवगम्यते। तस्मात् मुखमिव मुख्य इति शाकादिभ्यो यत् इति मुख्य शब्देन अभिधीयते। वैयाकरणानां सिद्धान्ते जाति गुण क्रिया द्रव्येषु च शक्तिः भवति। अलङ्कारिकानां च अयम् एव आशयः। मम्मटः वैयाकरणानां सिद्धान्तं सादरं स्वीकुर्वन् संकेतग्रहस्य चतुरो भेदान् निरूपितवान्। जातिः क्रिया गुणः संज्ञा वाच्योऽर्थः समितध्वनिः। वाच्यार्थ विषये नैयायिकाः त्रीन् संकेतान् प्रतिपादयामासुः। पारिभाषिकः संकेतः, नैमित्तिकः संकेतः, औपाधिकः संकेतश्च। भर्तृहरि संकेतद्वयं स्वीकृतवान्। आदानिकः अर्थात् नित्यः, आधुनिकश्च। यथा आदानिकश्चाधुनिकः संकेतो द्विविधो मतः। नित्य आदानिकस्तत्र या शक्तिरिति गीयते। कादाचित् कस्त्वाधुनिकः शास्त्रकाराधिविकृतः व्यङ्ग्यः। अभिधा लक्षणाभ्यां योऽर्थः नैव प्रकाशते तादृशोऽर्थः व्यञ्जनया प्रकाशते। व्यङ्ग्यार्थः वाच्यलक्ष्यार्थाभ्यां सर्वथा भिन्नः स्वतन्त्रोऽर्थः प्रकाशते। वाच्यार्थात् व्यङ्ग्यार्थभेदकानि अष्टौ तत्त्वानि विद्यन्ते।
उक्तं च विश्वनाथेन बोद्धस्वरूप संख्या निमित्त कार्य प्रतीति कालानाम् आश्रय विषयादीनां भेदात् भिन्नो विधेयतो व्यङ्ग्यः। अनेन प्रकारेण अष्टो भेदाः विद्यन्ते। व्यञ्जना शक्तिः, इयं शक्तिः गूढार्थ प्रतिपादिका। अभिधया लक्षणया च यो गूढोऽर्थः नैव विद्यते न ज्ञायते व्यञ्जनया तस्य अर्थस्य प्रकाशनम् अवश्यमेव भवति। यथा विरतासु अभिधाद्यासु ययार्थो बुध्यते परः सा वृत्तिर्व्यञ्जना नाम। हेमचन्द्रस्य मते अभिधया व्यक्तोऽर्थः सहृदयानां प्रतिभया कञ्चित् नवीनम् अर्थं प्रकाशयति। स नवीनोऽर्थः यया शक्त्या व्यज्यते सा व्यञ्जनेति। विश्वनाथस्य मते व्यञ्जनायाः पर्यायाः इमे शब्दाः ध्वनन गमन प्रत्यायन प्रभृतयः। व्यञ्जना द्विधा शाब्दी आर्थी च। शाब्दी व्यञ्जना पुनर्द्विधा अभिधा मूला लक्षणा मूला च। रसज्ञानाय व्यञ्जना आवश्यकी भवति। अनेन प्रकारेण अत्र स्फोटः प्रतिपादितः निरूपितः। स्फोटे च यथा अर्थज्ञानं भवति स्फोटात् अर्थस्य प्रकाशनं निश्चीयते तथैव अर्थस्य कथं चमत्कारः भवति। एकस्यैव शब्दस्य पृथक् पृथक् अर्थः अवसरानुभेदेन कालभेदेन गम्यते। किं तत्र कारणं भवति, किं तत्र प्रयोजनं भवति, एतत् सर्वम् अत्र निरूपितम्। अयं ज्ञातव्यः वर्तते विशेषेण यत् शब्दस्य यः विविधः अर्थः चमत्कृतो भवति तस्य अर्थस्य चमत्कारः केन माध्यमेन, केन साधनेन, केन विज्ञापनेन, केन गुणेन भवति, एतेषां सर्वेषां सार्थकं चिन्तनम् अवश्यमेव कर्तव्यं। संचिन्तनेन अध्ययनेन न एकत्र एतेषां समेषां चिन्तनं वर्तते। ग्रन्थान्तरेषु अलङ्कारसाहित्येषु तथा च व्याकरणस्य दर्शनप्रसङ्गेषु ग्रन्थेषु बहुत्र बहुधा एतेषां विषयाणां निरूपणं वर्तते। अतः ग्रन्थान्तरेषु अध्ययनं कृत्वा भवति कश्चित् पारङ्गतः विद्वान्। नमस्कारः, धन्यवादः।